ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 13వ అధ్యాయం క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం 27వ శ్లోకము. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. ఓ భరతవంశీయులలో శ్రేష్ఠుడా, ఈ సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క సంయోగము వలనే ఉద్భవించాయని తెలుసుకొనుము. యావత్ సంజాయతే यावत् सञ्जायते కించిత్ किञ्चित् యావత్ సంజాయతే కించిత్ यावत् सञ्जायते किञ्चित् సత్వం सत्त्वं స్థావర జంగమం स्थावरजङ्गमम् సత్వం స్థావర జంగమం सत्त्वं स्थावरजङ्गमम् యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ क्षेत्रक्षेत्रज्ञसंयोगात् క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ क्षेत्रक्षेत्रज्ञसंयोगात् తద్విద్ధి तद्विद्धि భరతర్షభ भरतर्षभ తద్విద్ధి భరతర్షభ तद्विद्धि भरतर्षभ క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ యావత్ సంజాయతే यावत् सञ्जायते కించిత్ किञ्चित् యావత్ సంజాయతే కించిత్ यावत् सञ्जायते किञ्चित् సత్వం सत्त्वं స్థావర జంగమం स्थावरजङ्गमम् సత్వం స్థావర జంగమం सत्त्वं स्थावरजङ्गमम् యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ क्षेत्रक्षेत्रज्ञसंयोगात् క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ क्षेत्रक्षेत्रज्ञसंयोगात् తద్విద్ధి तद्विद्धि భరతర్షభ भरतर्षभ తద్విద్ధి భరతర్షభ तद्विद्धि भरतर्षभ క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ యావత్ సంజాయతే కించిత్ यावत् सञ्जायते किञ्चित् సత్వం స్థావర జంగమం सत्त्वं स्थावरजङ्गमम् క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ क्षेत्रक्षेत्रज्ञसंयोगात् తద్విద్ధి భరతర్షభ तद्विद्धि भरतर्षभ యావత్ సంజాయతే కించిత్ यावत् सञ्जायते किञ्चित्। सत्त्वं स्थावरजङ्गमम्। सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात्। क्षेत्रक्षेत्रज्ञसंयोगात्। तद्विद्धि भरतर्षभ। तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। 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 यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् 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 क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। सर्वं श्रीकृष्णार्पणमस्तु।